केशवं बादरायणं सूत्रभाष्यौ कृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सदाशिव प्रवर्ततेयाच सर्व एव महारथाः। अस्माकं तु विशिष्टाये तानि बोध द्विजोत्तम। नायका मम सैन्यस्य संज्ञातं तान् ब्रवीमि ते। भगवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः। नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं। कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टकेतो विराटश्च सात्यकी च पराजितः द्रुपदो द्रौपदेया च सर्वैः। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना। त्वमेवापरे यज्ञं योगिनः उपासते यज्ञेनैवोपजुह्वति संयमाग्निषु जुह्वति इन्द्रियाग्निषु जुह्वति इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते। यज्ञा योगयज्ञास्तनापरे स्वाध्याय ज्ञानयज्ञाश्च यतयः संशितव्रताः। प्राणे जुह्वति प्राणं प्राणे प्राणं तथा परे प्राणापानसतिरुत्वा प्राणायामपरायणाः। अपरे प्राणान् प्राणेषु जुह्वति सर्वेन्द्रियैः यच्च पितकर्मषाः सनातनम् अयं लोकोऽस्ति पुरुषोत्तम एवं भवति यज्ञः यथा ब्रह्मणो मुखे। ममतीव च मे मनः एतानि च पश्यामि विपरीतानि केशव। न च श्रेयो न पश्यामि अत्वा न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च। किं नो राज्येन गोविन्द किं भोगजीवितेन वा। येषामर्थे काङ्क्षितं नः राज्यं भोगा सुखानि च। तैमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च। आचार्या पितरः पुत्राः तथैव च पितामहाः मातुलः स्वसुरः पौत्राः इति मानो जयेयुः। यानेव हत्वा न जिजीविषामः। एव स्थिता प्रमुखे धातराष्ट्राः। कार्पण्यदोषोपहतः स्वभावः। पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे। शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नं। न हि प्रपश्यामि ममापनुद्यात्। यच्छोकं शोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम्। सञ्जय उवाच एवमुक्त्वार्जुनेषु गुडाकेश परन्तप योऽस्य इति गोविन्दं हुत्वा तूष्णीं बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारत। सेनयोरुभयोर्मध्ये श्रीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोच्यस्त्वं प्रज्ञावादांश भाषसे। गतासु न गतासुंश नानुशोचन्ति पण्डिताः। न त्वेनाधिपतये नमः। सिंहाय अश्वस्वाय नमो नमः। नमो नमः सहस्रांशव आदित्याय नमो नमः। नमः उगाय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। प्रसर्गाय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय षड्घ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषापते नमः। तप्तचामिकराभाय वह्नये विश्वकर्मणे नमस्तमो विनिघ्नाय रवये सौमुखसाक्षिणे नाशयत्येष तेष तपत्येष हर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिणश्यतः। एव वेदाक्षरैः ऋतूनां फलमेव च यानि सस्यानि भूतेषु।